ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्णां रथमज्जां हस्तनादप्रबोधिनीं श्रियं देवीमुपाह्यहे श्रीर्मा देवी जुषताम् कांसोऽस्मितं हिरण्यप्राकारमार्धां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपाह्यये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्येण स्थितां तां वृणे आदित्यवर्णो तपसोऽधिजातो वनस्पतिस्तवक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायां तारयश्य लक्ष्मीः उपैतु मां देवसः कीर्तिश्च मन्नासः प्रातर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिबुद्धिं ददातु मे श्रुतिपाशामालां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् भूतिमसमृद्धिं च सर्वान् निनित मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां तामिहोपाह्यये श्रियम् मानसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मही श्रीश्रैतां यशः कर्दमेन प्रजाभूत मयि सम्भव कर्दमः श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु सिग्धेन चिक्लितव समे गृहे नीच देवी मातरं श्रियं वासय मे कुले आर्धां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहा आर्धयकर्णीं यष्टिं सुवर्णां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाशोषान् विन्देयं पुरुषानहम् सर्वमङ्गलमाङ्गल्ये शिवे सार्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।